करवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम नमः पाणिनि कात्यायन पतंजलिभ्यः शब्द विद्या संप्रदाय कर्तृभ्यो वंश ऋषिभ्यो महद्भ्यो मुनिभ्यो गुरुभ्यः नमस्कारः स्वागतम्। अद्य अस्माकं कक्षा संख्या वर्तते एकचत्वारिंशदुत्तरत्रिशततमी 341 श्लोक सॉरी 341st क्लास टू से एंड श्लोक इज ओनली 75 आर ओवर। पंचसप्तति तमः श्लोकः शतश्लोकेषु पठितः गतकक्षायां। एतस्य पंचसप्ततितम श्लोकस्य संबद्धौ द्वौ श्लोकौ वर्तेते। अस्माभिः एकः अपि श्लोकः न पठितः गतकक्षायां समयाभावात्। सो श्रीनिवास अद्य संबद्धम् एकं श्लोकं पठतु। इति आकरः इट्स अ कलेक्शन। आकरः मीन्स कलेक्शन समूहः। सुभाषितानां आकरः समूहः भाण्डागारः इति भिन्न तत्र नामधेयमपि वर्तते। तस्मात् आकरात् समूहात् सुभाषितानां समूहात् चितः स्वीकृतः अयं श्लोकः वर्तते। सम्बन्धः श्लोकः एव मुख्यश्लोकेन अनिद्राकारणानि इति वयं यत् पठितवन्तः। किमस्ति अत्र पदच्छेदं यदि कुर्मः जागति आदावेव इन् द बिगिनिङ्ग् ओन्ली देर् इस् ए प्रिण्टिङ्ग् एरर्। जागर्ति इति द वर्ब् इस् डबल् था इस् देर् दट् इस् जागर्ति ओन्लि सिङ्गल् था शुड् बि देर्। जागर्ति च सचिन्तः च आधि व्याधि निपीडितः। आदिव्याधिभ्यां निपीडितः आदिव्याधिभिः निपीडितः अथवा देन् जारः च प्लस् चोरः। जारश्चोरो जारः इति एकः शब्दः चोरः इति अन्यः शब्दः सन्धौ जारश्चोरौ इति जारश्च अयं चोरश्च जारश्चोरौ द्वन्द्वसमासः। एण्ड् लैक् रामकृष्णौ रामः च कृष्णः च रामकृष्णौ। परन्तु द्वन्द्व न क्षम्यतां तत्र केवलं सन्धिरस्ति। जारश्च चोरश्च जारचोरौ इति चोरौ इति न। बलिद्विष्टौ अन्यः शब्दः बलिद्विष्टः बलेः यज्ञस्य द्वेषि द्विष्टः द्विष्टः नाम हेटर् द्वेषि बलेः द्विष्टः बलिद्विष्टः बलि नाम तत्र सेक्रिफैस्। विषयी विषयेषु आसक्तः पुरुषः विषयी। धनलोलुपः धने लोलुपः धनस्य लोलुपः वन् हु इस् वेरि ईगर् ग्रीडी आफ् मनी। सो तत्र मुख्य शीर्षकं किं वर्तते अनिद्राकारणानि इति तत्र टैटिल् अस्ति। सो अतः अयं श्लोकः कथयति जागर्ति च सचिन्तः के पुरुषाः जागरणं कुर्वन्ति निद्रां न लभन्ते कीदृशा अथवा कीदृशाः पुरुषाः निद्रां न लभन्ति अत्र वर्णिताः। प्रथमः सचिन्तः सचिन्तः चिन्तया सहितः पुरुषः। यस्य पुरुषस्य मनसि चिन्ता वर्तते यः पुरुषः चिन्तया वर्तते चिन्तया विद्यमानः जीवन् वर्तते स निद्रां न लभते। प्रथमः पुरुषः चिन्तासक्तः इति सचिन्तः नाम चिन्तया आसक्तः पीडितः चिन्तापीडितः इति एकः। आधि व्याधि निपीडितः आधि आधिना व्याधिना आदि इति
मानसिक रोगः मनसः रोगः आदिः आदिः व्याधिः शरीररोगः मनसः रोगः आदिः शरीरस्य रोगः व्याधिः एताभ्यां द्वाभ्यां आदिना व्याधिना निपीडितः नितान्तं पीडितः अत्यन्तं पीडितः सो अयं द्वितीयः पुरुषः दिस् इस् द सेकेण्ड् पर्सन् हू इस् सफरिङ्ग् फ्रोम् मेण्टल् एस् वेल् एस् फिसिकल् एल्मेण्ट्स् वन् हू इस् सफरिङ्ग् फ्रोम् दि मेण्टल् एस् वेल् एस् फिसिकल् आदि व्याधि निपीडितः पीडितः टु हू इस् दि तृतीयः पुरुषः कः यः निद्रां न लभते जारः जारः नाम तत्र च्युतः पतितः पुरुषः जारः जारः इस् अ लवर् पारमूर् प्रेम्नि पतितः अधार्मिके प्रेम्नि पतितः पुरुषः जारः इति वन् हू इस् फालन् इन् टु इल्लिसिट् लव् अफेर् सो पारमूर् वट् वि से आङ्ग्लभाषायां पारमूर् इस् लव् सो जारः चोरः सरलशब्दः एव चोरशब्दस्य तस्करः इति चोरः नाम तस्करः सो जारः तृतीयः चोरः चतुर्थः बलि द्विष्टः बलिं द्वेष्टि यः पुरुषः बलिं यज्ञं यागं द्वेष्टि स पुरुषः बलिद्विष्टः बलेः द्विष्टः द हेटर् आफ् सेक्रिफैस् दि हेटर् आफ् सेक्रिफैस् विषयी अत्र कति पुरुषाः सचिन्तः एकः आदिव्याधिनिपीडितः द्वितीयः जारः तृतीयः चोरः चतुर्थः पञ्चमः बलिद्विष्टः षष्ठः विषयी विषयेषु आसक्तः पुरुषः विषयी षष्ठः धनलोलुपः धनस्य लोलुपः धने लोलुपः वन् हू इस् ग्रीडी आफ् मनी सो एते कति षड् सप्तजनाः एते सप्तजनाः निद्रां न प्राप्नुवन्ति निद्रां न लभन्ति यतोहि तेषां मनः सदा चिन्ताग्रस्तः पुरुषः निद्रां न लभते आदिना पीडितः आदिव्याधिपीडितः पुरुषः अपि तत्र निद्रां लब्धुं न शक्नोति जारः सदा तस्य मनः तस्यां स्त्रियामेव आसक्तं भवति मनः अतः निद्रा न आगच्छति चोरः सदा चिन्तयति कथं चोरयितुं शक्यते कथं चोरयामि इति बलिद्विष्टः अपि एवमेव विषयी विषयिणः पुरुषस्य मनः सदा विषयेषु एव वर्तमानं भवति अतः तस्यापि निद्रा न आगच्छति धनलोलुपः धनलोलुपः सदा धनविषये एव चिन्तयति अतः निद्रां न प्राप्नोति एवम् एते सप्तपुरुषाः अपि एकैकः पुरुषः अत्र जागर्ति आदौ पदं यद् तत्र अस्ति प्रयुक्तमस्ति जागर्ति इति जागर्ति जागरणं करोति इति एकैकः एतेषु सप्तजनेषु एकैक प्रत्येकं पुरुषः जागर्ति एव जागर्ति नाम निद्रां न निद्राति न निद्रां गच्छति न स्वपिति परन्तु जागर्ति सो दिस् जागृ श्रीनिवास सारी द वर्ब हियर् जागृ जागृ टु बी अवेक् जागर्ति जागृतः जाग्रति जागर्ति एकवचने प्रथमपुरुषे एकवचने थर्ड् पर्सन् सिङ्गुलर् जागृतः द्वितीय प्रथमपुरुष द्विवचन जागर्ति जागृतः जाग्रतः जागृति बहुवचने जागृति जागर्ति जागृतः जाग्रति अस्य प्रयोगः एकस्मिन् श्लोके अस्ति गीतायाः श्लोके या निशा सर्वभूतानां तस्यां जागर्ति संयमी इति स्मरति वा या निशा सर्वभूतानां या निशा सर्वभूतानां तस्यां निशायां जागर्ति इति एतदेव क्रियापदं जागर्ति संयमी योगी तस्यां निशायां जागर्ति इति
सो जागृति इति एकवचनम, जागृतः इति द्विवचनम, जागृति इति बहुवचनम। बहुवचने अंति इति न श्रूयते तत्र, यू वोंट गेट द साउंड ऑफ अंति व्हिच वी आर यूज्ड टू लिसन। भवति भवतः भवन्ति, ऑर्डिनरी स्पीकिंग दिस इज अ इररेगुलर वर्ब, यू कैन से स्पेशल वर्ब जागरू। सो दैट इज वन। नो, दिस इज क्रियापद न, व्हाट इज अकारत इकारत, नो अंत फॉर क्रियापदास। सो जागरू शब्द दैट इज वन थिंग। एंड सच एक्सप्लेन न, आधी इज मेंटल डिजीज, अगनी व्याधि इज फिजिकल, निपीडितः मीन्स ट्रबल्ड, नितांतं पीडितः अत्यंतं पीडितः निपीडितः, मैन हु इज वेरी मच ट्रबल्ड विथ मेंटल एज वेल एज फिजिकल एलिमेंट्स। जारः चोरः बलिद्विष्टः विषयी धनलोभ, सिंपल। यू कैन टेक ऑन द सेकंड वन। कुसहायि कुलरूपति भिन्नमात्य सुहृत् प्रजः कुर्याद्यथा समीक्ष्यैतत् सुखं स्वप्याच्चिरं नरः। संधयः बहवः सन्ति अत्र। कुसहायि कुनृपतिर्भिन्नामात्य सुहृत् प्रजाः, प्रजः सुहृत् प्रजः, कुनृपतिर्भिन्नामात्य सुहृत् प्रजः, कुर्याद् यथा समीक्ष्यैतत् सुखं स्वप्याच्चिरं नरः इति शुक्रनीतिः। कुसहायि मीन्स् किङ्ग् हु हेज़् गाट् ए बेड् फालोवर्, बेड् असिस्टेण्ट्, बेड् फालोवर्। कु मीन्स् कु इति कुबुद्धिः, कुमतिः, कुभोजनम्, आपोजिट् आफ् सु। कु मीन्स् बेड्, कुभोजनं सुभोजनम्, कुमति यस्, कुसहायि बैड फॉलोअर और बैड या फॉलोअर इज बेटर। कुनृपतिहि न सुनृपतिहि, कुनृपतिहि भिन्न अमात्य सुहृत् प्रजः। भिन्न अमात्य सुहृत् प्रजः नृपतिः, कुनृपतिः किं भवति, कुसहायि भवति। ए बैड किंग हु इज डिप्राइव्ड, भिन्न इयर मीन सेपरेटेड, भिन्न मीन सेपरेटेड, हु इज सेपरेटेड फ्रॉम हिज मिनिस्टर्स, कुनृपतिः भिन्न अमात्य सुहृत् प्रजः, अमात्येभ्यः भिन्नः, पृथक्कृतः, सेपरेटेड। एवमेव सुहृद्भ्यः भिन्नः भवति, पृथक्कृतः, प्रजाभ्यः अपि पृथक्कृतः, दूरीकृतः, पृथक्कृतः नाम दूरीकृतः। वन हु इज बीन मूव्ड अवे, सेपरेटेड, भिन्न मीन्स हियर सेपरेटेड, ओके, और वन हु इज डिप्राइव्ड, सेपरेटेड इज बेस्ट आई थिंक, भिन्न मीन्स हियर ब्रोकन, सेपरेटेड ओनली। That bad king who has been separated from his ministers, from his well-wishers, suhurd, friends, well-wishers and friends and the people. Get it? Saha ku nrupatihi yaha swasya tatra amatyebhyaha prutak krutaha asti, swa suhurdbhyaha prutak krutaha asti, duri krutaha asti, स्वप्रजाभ्यः अपि भिन्नः, दूरीकृतः अस्ति, तादृशः कुनृपतिः कुसहायि भवति। हि विल् हेव् नो फालोवर्स्। ए बेड् किङ्ग् हु इस् बीन् सेपरेटेड् फ्रोम् दीस् त्री पीपल् विल् हेव् नो गुड् फालोवर्स्। आर् ए बेड् किङ्ग् सेपरेटेड् फ्रोम् दीस् त्री पीपल् will have a bad follower only. In other words, you will have no followers. Kuryat yatha samiksha etat. What should you do?
तादृशः कु नृपतिः कु राजा किं कुर्यात् येन सु नृपतिः भवेत् सो दट् बै विच् ही केन् बिकम् ए गुड् किङ्ग् कु नृपतिः किं करणेन सु नृपतिः भवेत् बै डूयिङ्ग् वाट् केन् ही बी ए गुड् किङ्ग् दट् इस् एक्स्प्लेन्ड् हियर् कु कुर्यात् यथा कुर्यात् इस् यु नो क्रु धातु विधिलिङ्ग् कुर्यात् कुर्याताम् कुर्युः कुर्यात् यथा यु शुड् डू सच् ए थिङ्ग् समीक्ष्य एतत् हेविङ्ग् ओब्सर्व्ड् हेविङ्ग् एक्सामिन्ड् इस् ओन् फाल्ट् समीक्ष्य एतत् कुर्यात् यथा इन् सच् ए वे सुखं स्वप्यात् चिरं नरः यु शुड् डू सच् एन् एक्ट् आफ्टर् ए थरो इन्वेस्टिगेशन् वेर् ही वेण्ट् राङ्ग् सो दट् सुखं स्वप्याप्त् स्वप्याप् मीन्स् स्व निद्रां गच्छेत् सुखं निद्रां गच्छेत् यथा चिरं नरः एज् मेन् मीन्स् सिटिज़न् आर् ही हिम्सेल्फ् बट् ऐ थिङ्क् हियर् ही शुड् डू सच् एन् एक्ट् आफ्टर् एक्सामिनिङ्ग् हिस् ओन् फाल्ट्स् दट् नरः इस् singular but it denotes people swapyat because naraha could also be plural if the verb were to be plural but here swapyat is there swapyat swapyatam swapyuhu swapatu sleep swapyat is ekavachana therefore we take nara shabda also ekavachana otherwise as I told you nara shabda can be plural also nru narau naraha nru shabda rukaranta नृ नृसिंह यु नो द वर्ड् नृसिंह इन् नृसिंह नृ वि रैट् नरसिंह नृसिंह बोत् आर् सेम् बट् देर् इस् ए सपरेट् शब्द ऋकारान्त ऋ ऋषि ऋकारान्त नृ ना दट् बिकम्स् ना नरौ नरः ऐम् सारि ना नरौ नरः नरं नरौ नृन् नृ नृे नृभ्यां नृभिः So it goes like that. Naraha there appears in the Bahuvachana. What I am trying to tell you is that. So sometimes here citizen means citizens we can take. So what is the second line saying? He should do such an act by which people, Naraha means Janaha Naraha, Sukham Swapyag. So that people should sleep happily. He should rectify himself, the king should rectify. How? Samikshya etat kuryat. Kuryat yatha samikshya etat sukham swapyat naraha. As the people can go to sleep, including himself. When people sleep, he can also sleep. So is it clear? Yes. So only thing is, sandhis are plenty. Ku sahai ku nrupatihi. That nru shabda is here also, nrupati. Nrunam patihi nrupatihi, nrupatihi. Bhinna amatya suhrut prajaha. A king who has been separated from his own ministers, well-wishers, friends and the people, having no good follower, kuryat should do such an act, yatha, in such a way, samiksha etat, after examining the situation, Sukham in such a way that he should do an act. Sukham swapyat chiram naraha. His people, so that his people should sleep happily forever. Chiram, chirakalam, sukham swapyat naraha. Yatha, yatha, swapyat tatha kuryatiti. Now tatha is understood. So this is Sukraniti. So a king who has done wrong should rectify himself in such a way that his people should be sleeping comfortably. That is the sense here. So, evam rupena asmakam katamaha slokaha pancha saptati pancha saptati tamaha slokaha api samaptaha. We have finished the 75th sloka also. Entering into abhyasa pancha dashamaha abhyasaha sloka sankhya as usual we go down to do
I think all poems are printed properly here in small letters. Srinivas, you can take up first one. Riktasthanani Purnam. Yeah? Riktasthanani. Yeah, Riktasthanani Purnam. Purayata. Pitru Paitamaham Rajam Praptavan Svena Karmana. What is that? Jumping? Anaye. Anaye Stitaha. Different exercise, you know. So, okay. Pitru Paitamaham Rajam Praptavan Anaye Stitaha. So, here you use the verb which is taking from the second line of the poem, 71st, which is printed on this page. Anaye Stitaha Bhramshayati Vayuhu Abhramiva Asadhyah. Vayuhu Abhramiva Asadhyah. Abram asadhya iva, because iva is given at the end. Vayuhu abram asadhya iva. So we repeat here. The first half is simple. Anaye sthitaha bhramshayati vayuhu abram asadhya iva. So a little differently given from the previous. It has been given in the last also, 14th one. Second. Gavaha Pashyanti. Very simple. Gavaha Gandhena Pashyanti. This is also an order I told you. Patantara is there. Brahmanaha Vedaihi Pashyanti. Rajanaha Chakshurbhyam Pashyanti. Chakshurbhyam. Everywhere subject and verb are given, Srinivas here. Getting? See, Gavaha Pashyanti. Katham Pashyanti, you have to fill up. Brahmanaha Pashyanti, Rajanaha Pashyanti. Rajanaha Charaihi Pashyanti. Sorry. Kshamyatam. Rajanaha Charaihi Pashyanti. Charachakshavaha. Rajanaha Charaihi Pashyanti. Itarejanaha Chakshurbhyam Pashyanti. Yeah, that is very simple. Second, third one. Aprushtaha Yasya. Parabhavam na ichet, ne ichet, parabhavam. So here third one, aprushtaha, without being asked, yasya, whosoever's, parabhavam na ichet, tasya, I think everything is done. So only one blank, that is aprushtaha yasya parabhavam. Fill in the parabhava shabda, taking from the second line, last word in the poem, number 73. Next, fourth. Rajan. No, Priyavadinaha Purushaha. Satatam Priyavadinaha Purushaha Sulabhaha. Sulabhaha. Priyavadinaha, you fill up from the poem, fourth poem, there is 74th poem. First line, last word, you can show them also. Next, apriyasya tu patyasya, vakta, I think only one word, apriyasya tu patyasya, srotacha durlabha, that is it, vakta, only vakta you have to write. So only two words in this filling up, satatam priyavadinaha plus vakta, vaktur shabda vakta, last one in the Prathamamsha, Balavata Abhiyuktam, Durlabham, Heena Sadhanam, Hatas, Durlabham only, Durlabham, Heena Sadhanam, Hrutasvam, Kaminam, Chauram, that's all. So you have to take the two fillings here, Prajagaraha, Balavata Abhiyuktam Durlabham, and next blank is? Durbalam. Durbalam only, what I said? Durbalam. We said something?
ओ समथिंग इज हैपनिंग टुडे ओके प्रजागराह बलवता अभियुक्तम दुर्बलम एंड देन नेक्स्ट ब्लैंक इज हृतस्वम हृतस्वम कामिनम एवरीथिंग इज गिवन देयर सो दिस इज नो नीड टू राइट आई सपोज वी रिपीट द लास्ट वन दुर्बलम एंड हृतस्वम द्वितीय अंश सेकंड पार्ट इज एकेन पदेन उत्तरम लिखते कस्मिन् स्थितः राजा राज्यम नाशयति इन सिचुएटेड इन व्हाट डज किंग डिस्ट्रॉय हिज किंगडम सो दट ईज फर्स्ट श्लोक मस्ट बी देर अन ये रिमेंबर करेक्टली अनये ओनली अनये स्थितः अनये स्थितः राजा राज्यम नाशयति ए किंग इन्वॉल्वड इन बैड पॉलिसी बीइंग इन बैड पॉलिसी डिस्ट्रॉयज हिज किंगडम अनये स्थितः रॉन्ग पॉलिसी बैड पॉलिसी टू राजानः कैः पश्यन्ति विथ व्हाट डू द किंग सी लाइक जस्ट नो वी हैव डन चारैः कैहि चारैहि सो सब्स्टिट्यूट कैहि विथ चारैहि राजानः चारैहि पश्यन्ति जस्ट लाइक वी डन द फर्स्ट वन थ्री सामान्य जनाः काभ्यां पश्यन्ति कॉमनर्स सी विथ व्हाट डू द कॉमनर्स सी चक्षुर्भ्यां इतरे जनाः नाउ हियर द वर्ड इतरे जनाः इज रिप्लेस्ड बाय सामान्य जनाः काभ्यां पश्यन्ति चक्षुर्भ्याम नेत्राभ्याम लोचनाभ्याम नयनाभ्याम दट आल्सो कैन बी चेंज्ड इफ यू वांट वाई चक्षुर्भ्याम विच इज देयर इन द टेक्स्ट नयनाभ्याम चक्षुर्भ्याम नेत्राभ्याम पश्यन् फोर कीदृशाः पुरुषाः सुलभाः हाँ सो कीदृशाः टेक आउट प्रियवादिनः पुरुषाः सुलभाः सो कीदृश इज रिप्लेस्ड बाय प्रियवादिनः निद्रायाः अभावः इति कस्य पदस्य अर्थः ऑफ विच वर्ड्स मीनिंग इज लैक ऑफ स्लीप कस्य हैज टू बी रिमूव्ड रिप्लेस्ड रादर कस्य पदस्य देन यू से निद्रायाः अभावः इति प्रजागरः पदस्य अर्थः प्रजागर प्रजागरस्य पदस्य और कस्य इफ यू वांट टू पुट इट प्रजागरस्य यू कैन से और प्रजागर इति पदस्य प्रजागरः इति पदस्य अर्थः देन सिक्स्थ ब्राह्मणाः कैः पश्यन्ति वेदैः पंडिताः पश्यन्ति ब्राह्मणाः सो कैः वेदैः सेवन्थ कीदृशस्य पथ्यस्य वक्ता श्रोता च दुर्लभः What we did just now, apriyasya. Ki drushasya will be replaced by apriyasya, pathyasya, vakta, srota, cha, durlabha. Then, eighth one. Kena should be substituted, I mean, answer. Gavaha, gandhena pashyanti. Gandhena pashyanti, that is the first poem. Gavaha, gandhena pashyanti. So as I told you in the previous class, here gavaha is only an indicatory word for all the animals. Not necessarily only cows see, identify things with the smell, all animals mostly. Third amsha, yathochitam sandhim, sandhi vichedam va kuruta. Now depending whether sandhi is there or not, you have to see. Vayuhu is there. Abhram, Vayu plus Abhram, Vayur Abhram. This is what Sandhi? Our Visarga Sandhi. Refa. Iva plus Savarnadirga Sandhi is coming. Iva plus Asadhya, Iva Asadhya Savarna. Third one. Brahmshayati Anaye. This is Yanadesha Sandhi. Brahmshayati Anaye. Brahmshayati Anaye that they can see in the poem. Last one, no, first one only. Yeah, first sloka here, I mean 71 sloka,
Second line, second word, Bhramshayatya, that is Yanandesha Sandhi. Please look to the poem first poem where the word is given joined. Then the sixth one, Srinivas. Rajanaha plus Chakshubhyam. Fourth one, sorry. Rajanaha. Rajanas Chakshubhyam. Rajanas Chak. This is also Visarga Sandhi. Rajana, where you can see in the first only. Isn't it? Yes. Second one. Rajanas Chakshurbhyam. This is Visargasya Shakara. So this is also Visarga Sandhi. Fifth one. Aprushtaha. Again Visarga Sandhi. Aprushtaha plus tasya. Aprushtastasya. Visargasya Sakara. Aprushtaha plus tasya. Aprushtastasya. Six. This is Gunasandhi. Na plus ichet, nechet, na plus ichet. Very simple. And the last one is Durbalam. Yeah, Sandhi is there. Durbalam. Ma should be written out. In breaking the Sandhi. Durbalam, the ma letter should be fully written. Hina Sadhanam. When you join, it becomes Durbalam Hina Sadhanam. So these are the simple Sandhis here. Tritiya Amshaha Api Samaptaha. Chaturtha Amshaha. Purnena Vakyana Uttaram. Now, Kidrusham Rajyam Praptavan. I think this is a first poem. No. Yeah. Kidrusham Rajyam Praptavan. What type of kingdom has the king got? I think you have to write the whole thing. Pitru Paitamaham Rajyam Praptavan Svena Karman. Kidrusham he says. So, if it is Purna Vakyam, Pitru Paitamaham Rajyam Praptavan. If he wants that much only. Kidrusha means what type of kingdom? Pitru Paitamaham Rajyam. That's all. You take out Kidrusha. Again, it looks like one word answer only. I thought the whole poem fits in but doesn't. As for the question here. Pitru Paitamaham Rajyam. That's it. Second. Come Bhramshayatu. But only practice you have to make, Srinivas. You have to write out in the book or in your notebook the full sentence here. Vayuhu kam bhramshayati, vayuhu abhram bhramshayati, abhram, abhra shabda. Is it okay? So you write out there, vayuhu abhram bhramshayati. Air dispels the cloud. Three, yadi kasya chit parabhavahana ishyet, tarhi aprushtaha apikim bruyat. यदि कस्यचित् पराभव भवः न इष्यते तर्हि शुभं वा यदि वा पापं द्वेषं वा यदि वा प्रियं. सो दिस होल थिंग हैज टू बी रिटन. ब्रूयात् किम, टेक आउट किम. दिस इज द पोएम, थर्ड वन, 73rd पोएम. फुल आंसर वुड बी श्रीनिवास. यह यदि कस्यचित् पराभवन इष्यते तर्हि शुभम, देन यू से शुभम वा यदि वा पापम द्वेषम वा यदि वा प्रियम ब्रूयात्. अपृष्टस्तस्य ओके, दैट होल थिंग. फोर्थ वन, यह बलवता सह विरोधम करोति तम के आविशन्ति. द वन हू opposes or confronts with the mighty man, strong man, what do enter him? What things do affect him, affect the person who is confronted with a strong man? That is the last one, Prajagaraha. So full answer, Srinivas, yaha balavatasah virodham karoti tam prajagaraha avishanti.
स्लीपलेसनेस तम प्रजागराह आविशंति दे एंटर दे टेक ओवर हिम एंटर एंड द लास्ट वन कीदृशस्य वीनो अप्रियस्य च पथ्यस्य टू थिंग्स यू हैव टू राइट अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः द स्पीकर एंड द लिसनर ऑफ अनप्लेजेंट ट्रूथ आर रेयर सो इज इट ओके सो लास्ट वन इज कीदृशस्य आंसर विल बी अप्रियस्य तु पथ्यस्य तु इज देयर इन द टेक्स्ट इफ यू वांट टू गेट इट अप्रियस्य तु पथ्यस्य वक्ता श्रोता च दुर्लभः पंचमः अंशः भिन्नं पदं चिनुता नाउ यू एज वी हैव बीन डूइंग टेक आउट द ऑड मैन आउट ऑड वर्ड आउट व्हिच वन इज फर्स्ट वन सिनवास बलवता गंधेन कर्मणा प्रियवाजनं हाउ लॉजिक योर एक्सप्लेनेशन बलवता इज तृतीया एकवचन गंधेन इज तृतीया एकवचन कर्मणा तृतीया एकवचन प्रियवादिनः इज प्रथमा नो नो प्रथमा बहुवचन इट कुड बी ऑल्सो एज यू सेड पंचमी एंड षष्ठी एकवचन ऑल्सो बट वाट एवर इट इज इफ इट इज प्रथमा बहुवचन ऑल्सो इट इज औट ऑड पंचमी षष्ठी ऑल्सो औट यू आर राइट प्रियवादिनः इज भिन्नं पदम अतः निष्कास्यम् सेकंड वन सो वाट इज द कॉमन प्रियवादिना बिकॉज अभ्रम इज द्वितीय कृतस्वम इज द्वितीय पराभवम इज ऑल्सो द्वितीय प्रियवादिना इज तृतीय देयर प्रथमा बहुवचन इज गिवेन प्रियवादिनः हियर प्रियवादिना इज तृतीय एकवचन देयर फॉर प्रियवादिना इति पदम भिन्नमस्ति दैट इज डिफरेंट ऑड थ्री रावः वक्ता प्रजागराः चारैः व्हिच वन यू टेक आउट गावः इज प्लूरल वै या ऑल आर प्लूरल बट विभक्ति चेंज इज देयर लाइक गावः इज प्रथमा बहुवचन प्रजागराः प्रथमा बहुवचन चारैः तृतीया बहुवचन ऑल आर इन बहुवचन ओनली वक्ता इज सिंगुलर देयरफॉर यू आर राइट टेक आउट फोर्थ अनये अप्रियस्य पथ्यस्य राज्ञः वै सप्तमी अनये सप्तमी अप्रियस्य षष्ठी पथ्यस्य षष्ठी राज्ञः इज आल्सो षष्ठी अनये इज सप्तमी देयरफॉर भिन्नम लास्ट वन श्रोता दुर्लभः अपृष्टः राजन् श्रोता नो श्रोता इज प्रथमा एकवचन दुर्लभः प्रथमा एकवचन अपृष्टः प्रथमा एकवचन राजन इज व्हाट संबोधन संबोधन सो विभक्ति चेंज इज देन संबोधन दट इज इट इज वोकेटिव देयरफॉर राजन आउट सो वी विल जस्ट गो बैक फास्ट प्रियवादिनः फर्स्ट सेकंड प्रियवादिना थर्ड वक्ता फोर्थ अनये फिफ्थ राजन एंड द रीजंस वी हैव ऑलरेडी गिवन आउट सिक्स्थ अंश केकेन यथोचितं मेलनं कुरुत नाउ यू मैच द फॉलोइंग हू सी विथ व्हाट As we have seen in the poem, Gavaha Gandhena Pashyanti. So, Kena Pashyanti means with what do they identify? Gavaha Gandhena. So, first to match with Gha, Brahmanaha Vedaihi, very simple, Rajanaha Charaihi, and the last one is Rejanaha Chakshurbhyam. So, it is very simple. So, Kena, but the question see, Kena Pashyanti, who with what see identify? Kekena. Okay, that is a very simple exercise. Now, seven. I think this is also based on a poem. Poem number is last one, 75th poem. Prajagaraha Kama Vishuddhi. Sorry.
क्षम्यता कम आविशन्ति इति रेखा चित्रे पुरे नाउ एज वी हैव डन अर्लियर श्रीनिवास वन स्टार्टिंग विद बलवता अभियुक्त टू दुर्बलम ऑलरेडी हैज गिवन हीन साधनम कृतस्वम कामनम इज गिवन चौरम दैट्स इट सो वी रिपीट सेकंड वन फिलिंग इज दुर्बलम दुर्बलम फोर्थ वन इज हृतस्वम हृतस्वम एंड द सिक्स्थ वन अल्टरनेटिवली फिलिंग इज देयर चौरम दैट्स इट सो दिस इज बेस्ड ऑन 75th श्लोक अष्टमांशः वाच्यं परिवर्तय नाउ दिस इज ए टेस्ट फॉर स्टूडेंट्स वाच्यं परिवर्तय चेंज द वॉइस हियर ते राज्यं प्राप्तवन्तः विच वॉइस इज दिस यूनिवर्स इज इट एक्टिव वॉइस और पैसिव वॉइस Is it Karmani Prayoga or Kartari Prayoga? Kartari Prayoga means active voice. Karmani Prayoga means passive voice. What voice it is? Te Rajyam Praptavantaha. Now you have to recall your previous exercises. Is it active or passive? Active only. That's it. You are right. Te Rajyam Praptavantaha. So if it is active, it has to be turned into passive. Yadi Kartari Prayoga Asti, Etad Vakyam Karmani Prayoga Parivartaniyam. कथम कुर्मः हाउ डू वी डू नाउ व्हाट इज द प्रोसीजर ते शुड गो टू तृतीया तैहि राज्यम इज द्वितीया गोस टू प्रथमा सिंस इट इज नपुंसक इट इज द सेम वर्ड तैहि राज्यम प्राप्तवन्तः इज इन कंसोनेंस विथ ते प्राप्तवन्तः बट हियर द प्राप्तवन्तः शुड गो विथ राज्य शब्द राज्य शब्द विल कम टू प्रथमा एंड देयरफॉर व्हाटएवर कम्स इन प्रथमा विल बिकम बिहेव लाइक सब्जेक्ट कर्ता सो कर्तृ अनुगामी इट शुड बी दिस वर्ब शुड बी ऑलवेज सो ते बिकम्स तैहि राज्यम गोस टू प्रथमा इज राज्यम प्राप्तवन्तः विल बिकम दिस इज तवतु प्रत्ययांत प्राप्तवान प्राप्तवन्तौ प्राप्तवन्तः वेरी वेल इन एक्टिव वॉइस कर्तरि प्रयोगे प्राप्तम दैट्स इट बिकम्स प्राप्तम गोइंग इन कंसोनेंस विथ राज्यम तैहि राज्यम प्राप्तम दैट्स इट दैट इज किंगडम वाज ऑब्टेन्ड बाय देम दे ऑब्टेन्ड आंग्ल भाषायां ते राज्यम प्राप्तवन्तः अर्थः आंग्ल भाषायां दे गॉट द किंगडम पैसिव कर्मणि तैहि वैद्यम राज्यम द किंगडम प्राप्तम वाज ऑब्टेन्ड किंगडम वाज ऑब्टेन्ड बाय देम दे ऑब्टेन्ड द किंगडम राइट टू गौः दिस इज आल्सो एक्टिव वॉइस गौः गंधेन पश्यति सो एज वी नो द पोएम आल्सो गौः इज प्रथमा पुट इट इन तृतीया इट गोस टू तृतीया गवा गवा गंधेन इज तृतीया दिस बिकम्स द सब्जेक्ट नाउ प्रथमा गवा गंधः पश्यति इज सिंपल लट प्रेजेंट टेंस वर्ब इट शुड बिकम पैसिव वर्ब पश्यति बिकम्स दृश्यति सो हाउ इज द चेंज गवा दिस आई हैव टू राइट गवा गंधः दृश्यति ओके ओरली आई विल डू नाउ आई विल राइट डाउन जस्ट Three. Raja This is also again active voice. Karmani Kartari Prayoga asti. Raja should go to Tritiya. Like the Gauhu Prathama became Tritiya Gava. Raja is Prathama. Goes to Tritiya Vibhakti. Rajna. Raja becomes Rajna. Charaihi, which is in Tritiya, should go to Prathama. चाराह राज्ञा चाराह दृश्यन्ते वेट ए मिनट राजा चारैः पश्यन्ति राजा पश्यति राजा चारैः पश्यति नो चारैः स्टैंड सेम हियर Charai is instrumental here, not a dvitiya. It is not the object here. Object only becomes subject.
Charashabda is not objective or instrument. So instrumental case will remain instrumental only. Ragna charaihi drushyati. Maybe I don't know in English. Ragna charaihi drushyati means a king. It can't be translated so well in English. A king is seen with his spies. No, not well going. But we can only do in Raja, Ragna, Charaihi Drushyati. It is seen by the king with the help of the spies. It is observed by the king with the help of the spies. That will be the meaning. Rajna Charaihi Drushyati. Okay, fourth. Rajagraha Chauram Avishati. This is also Kartari Prayoga, active voice. Prajagarena. Now, Chauram is object here. This is karma. Karma becomes karta in passive voice. So, Prajagarena Chauraha. Chauraha. Chauram to Prathama Chauraha. Avishyati. Avishyati. Passive. Avishyati. Passive. Avishyati. Fifth one. Vayavaha abhram bramshayanti. Vayavaha abhram bramshayanti. This is also active voice. But I don't know. All are given in active voice. Kartari Prayoga. Vayavaha. So you change Vayavaha into Tritiya. This is Prathama Bahuvachana. Goes to Tritiya Bahuvachana. Tritiya Bahuvachana would be? Vayuhu, Vayu, Vayavaha, Vayum, Vayu, Vayun, Vayuna, Vayubhyam, Vayubhihi. Vayubhihi, Abhra is Napumsakalinga Shabda. So in Dvitiya it is same, Prathama it is same. Vayubhihi Abhram Bhrashyati, Bhrashyati. Bhramshayati, Bhramshayanti is in active voice. Vayavaha subject go, verb is Brahmashayanti, but Vayubihi Abhram Bhrashyati. So these I will write Srinivas. Just this one small exercise need to be written. Exercise, main exercise number? 15. Abhyasaha. And part? Part 8. Regular 8. I will not write this. Taihi. Prapta Vandaha becomes Prapta. Two. Gava. Gauhu Gandhena Pashyanti. What is it? Gauhu Gandhena Pashyati. Gava Gandhena only. Oh, that's it. Here the verb is Drushyati. This is important. Three. Raja Charaihi Pashyati Rajna. Rajna. Charaihi will be same. Sorry. Drushyati. This is creating a problem. Underlining. Fourth. Prajagraha Chauram Avishati. Prajagarena. Prajagarena. Chauraha. Chauraha. What is the verb? Avishyati. Avishyati.
वायु वायवः वायुभिः अपरं स्टैंड सेम अपरं अपरं ओ सत्यं प्रश्यति ओ यू आर टेकिंग प्रश्यति अभ्रम प्रश्यति चौर हाँ देर इज ए सिमिलरिटी चार ही चौर No, I thought I am mistaken putting that autva somewhere. Vayumihi abhram prashyate. See, if you put au on cha, it becomes chaura, chauraha. And just replacing charaihi, that is dhrutiya, this is ekavachara. Oh my God, charaihi chauraha. Charaihi. Okay, charaihi is... Yes. Right. नवमः अंशः विलोम पदानि ऑपोजिट्स मेले तनो मैच द ऑपोजिट्स हियर प्रियस्य अप्रियस्य घ अप्रियस्य वेरी गुड अपृष्टः पृष्टः पृष्टः यू कैन वेरी इजीली मेक आउट घ सुलभः दुर्लभः दुर्लभः ज्ञ एंड फोर्थ पुण्यम पापम वेरी एनीबॉडी विल टेल दिस द्वेष्यम प्रियम प्रियम च प्रजागरः निद्रा सो ऑपोजिट्स आर वेरी सिंपल प्रियस्य अप्रियस्य अपृष्टः पृष्टः सुलभः दुर्लभः पुण्यम पापम द्वेष्यम प्रियम एंड देन प्रजागरः निद्रा सो अन्ते गत्वा अन्ततो गत्वा योग्यता विस्तर एक्सटेंशन ऑफ एक्सरसाइज हियर तक्तवतु प्रत्ययोः कानिचन उदाहरणानि नाउ यू आर अगेन रिमाइंडेड हियर ऑफ दि पार्टिसिपल्स वी स्टडीड कृत् प्रत्ययानि यानि अस्माभिः पूर्वं बहुकालात् पूर्वं पठितानि सन्ति तानि अत्र स्मारितानि पुनः एकवारं तक्तवतु प्रत्ययोः कानिचन उदाहरणानि सो पुल्लिङ्गे सः राज्यं प्राप्तवान् तेन राज्यं प्राप्तम् जस्ट् लैक् वी हव् डन् हियर् प्राप्तं स्त्रीलिङ्गे सा पुस्तकं पठितवती सा विकंस्थया पुस्तकं पठितं पुस्तकं पठितं बिकास् पुस्तकम् इस् सब्जेक्ट् इन् दि पेसिव् वाय्स् सो पठितं बिकम्स् इट् इस् अदर्वैस् इन् दि एक्टिव् वाय्स् कर्तरिप्रयोग सा इस् दि सब्जेक्ट् पठितवती इस् देर् शी रेड् What was read in the passive? Book was read. Book is important. So, Napunsakalinge, same thing. Mama mitram phalam bhuktavan. Oh. Mitra shabda is Napunsakalinge shabda. So, as per that, bhuktavat. But this is a not a very homely, comfortable example here. Something else should have been given. Because mitra shabda is Napunsaka, We have to use that bhuktavat only. So anyway, mama mitrena phalam bhuktam. Bhuktavat becomes bhuktam. So watch these changes in the passive voice, karmani prayoga. Praptavan becomes praptam, patitavati becomes patitam, bhuktavat becomes bhuktam. As per the object becoming subject, rajyam praptam, pustakam patitam, phalam bhuktam. So, all you have to imagine, two parties, upapada tatpurushaha. There is a variety of compound word called upapada tatpurushaha, and that is introduced here. Priyam vadati iti priyavadin. So, priyavadin is explained. Priyavadin is a person who speaks nice, who speaks beautifully, good.
प्रियं वदति इति प्रियवादिन सो दिस शुड बी डिराइव्ड लाइक प्रियवादी प्रियवादिनौ प्रियवादिन लाइक या गुणिन शब्द गुणी गुणिनौ गुणिनः लाइक जलम ददाति इति जलदः अनदर वन जलम ददाति इति जलदः व्हाट इज जलदः क्लाउड जलम ददाति इति जलदः जलदः नाम मेघः दैट विच गिव्स वाटर डोंट मिस्टेक इट फॉर टैप टैप आल्सो गिव्स वाटर But unless cloud gives you water, you won't get through the tap also. So next one, satyam vadati iti satyavadin. Similarly, on the other side, jale jayati iti jalajam. Jale jayati iti jalajam. Jale in the water, jayati is born. Therefore, jalajam. जलजम जलजम इज एक्सप्लेन्ड जले इन द वाटर जायते ज स्टैंड्स फॉर जायते इति जलजम नीरजम पंकजम पंके जायते इति पंकजम व्हाट इज बोर्न इन द मड पंके जायते इति पंकजम लोटस वेयर डज लोटस वेयर इज लोटस बोर्न इन द मड सो पंकजम जलजम थर्ड वन मनः हरति इति मनोहरः डिफरेंट प्रत्यास कम वाई दिस इज नॉट हरिन यू कैन से बट प्रत्यास आर सो मेनी संस्कृत बीइंग वेरी रिच लैंग्वेज मनः हरति इति मनोहरः एंड दिस गोज लाइक राम शब्द अकारांत पुल्लिंग मनोहरः मनोहरौ मनोहराः वेयर एज द अबव टू सत्यवादिन प्रियवादिन आर लाइक गुणिन शब्द इन्नंतस देयर भुवं पाति इति भूपः भुवं पाति इति पाति नॉट पालयेत् पाति पाति रक्षति रक्षति इति पा रक्षणे पा मीन्स हियर पालने रक्षणे व्हाट एवर इट इज सो भुवं पाति इति भूपः द प्रोटेक्टर ऑफ द अर्थ भुवं मीन्स द अर्थ पाति प्रोटेक्ट्स पाति नाम पालयति एंड दैट इज हाउ इट इज कम भूपः नृपः नृपः वी हैव स्टडीड नाउ वन वर्ड नृपाल नृपः नृन् पाति इति नृपः वन हू प्रोटेक्ट्स द पीपल इज कॉल्ड नृपः फोर्थ वन या स्वर्णं करोति इति वन हू प्रिपेयर्स द गोल्ड ऑर्नमेंट स्वर्णकार गोल्ड स्मिथ स्वर्णम करोति इति स्वर्णकारः देन लास्ट वन हियर राइट पादाभ्यां पिबति इति नो दिस इज रॉन्ग एक्चुअली टू फॉर ट्री यू कैन नॉट हैव ओनली टू फीट सो पादाभ्यां शुड नॉट बी देयर इन द टेक्स्ट इट शुड बी पादैः पिबति इति पादपः बिकॉज़ अ ट्री डज नॉट हैव Like we have two. All the roots are supposed to be its feet. The vitpatti is like that. Padaihi pibati iti padapaha. That which drinks water with its feet, not 2 feet. So padabhyam doesn't hold good. We'll change it. Padaihi. I will write also. This last vitpatti, please correct it. What is the number? 9, 10. This is Vistara. Oh, anyway. Padabhyam change to Padaihi. This is better. It visible good? पादैहि पिबति इति पादपः ट्री इज कॉल्ड पादपः इन संस्कृत बिकॉज़ अ ट्री ड्रिंक्स विथ इट्स फीट फीट आर इट्स रूट्स पाद सो पादाभ्याम इज नॉट करेक्ट लॉजिकली सो पादैहि पिबति इति पादपः एवं समयः समाप्तः
And the third part will do it in the next class. Vam Bhuyat.